सर्वेभ्यो नमः। देववाणी संस्कृतं यूट्यूब चलदृश्यं प्रति भवतीनां च हार्दं स्वागतम्। मित्राणि, अद्यतः एका नूतना श्रृंखला आरभ्यते। अस्याः श्रृंखलायाः नाम वर्तते संस्कृतावबोधनाभ्यासः। अर्थात अस्माकं अनेके पाठकाः अत्र संस्कृतं पठन्ति, परं यदा कश्चित् जनः संस्कृतेन वार्तालापं करोति, संभाषणं वा, तदा ते अस्माकं पाठकाः एवं चिन्तयन्ति यत् एषः जनः धाराप्रवाहेण संस्कृतं वक्तुं समर्थः, परम् अहं पठामि, अहं वक्तुं न समर्थः। वक्तुम् इति त्यजतु, ते एवमपि चिन्तयन्ति अन्यः कोऽपि संस्कृतेन संभाषणं करोति, तदा सः किं वदति, तस्य संभाषणस्य कः अभिप्रायः न ज्ञातुं शक्यते, अवबोधनं न भवति। एतत् विचार्य मया एषा श्रृंखला आरभ्यते। अस्यां श्रृंखलायाम् अहं भवतीभ्यश्च एकां संस्कृतकथां श्रावयामि। शनैः श्रावयामि। शोभनम्। भवतीभिश्च ध्यानेन श्रोतव्यम्। प्रत्येकस्य शब्दस्य ध्यानपूर्वकं श्रवणं करोतु। तत्र श्रवणकाले एवमपि चिन्तनीयं, मया उक्तेषु शब्देषु किं वचनम् अस्ति, किं लिंगम् अस्ति, का विभक्तिः अस्ति, एवं भवन्तः भवत्यश्च संस्कृत अनुवादं जानन्ति, परंतु संस्कृत संभाषणं श्रुत्वा तस्य अर्थस्य अवबोधनं कर्तुम् असमर्थाः। तदर्थम् अभ्यासार्थं संस्कृतावबोधनाभ्यासः, अर्थात कश्चिदपि जनः संस्कृतेन संभाषणं करोति, तदा यदि भवान् वा शृणोति, तदा अवगमनं भवेत्। एषः एतद् वदति, एषः एतद् वक्तुम् इच्छति। शोभनं। चलन्तु। एषा एका पुस्तिका अस्ति, बालकथा सप्ततिः। शोभनं। पुस्तिकायाः नाम किमस्ति? पुस्तिकायाः अथवा पुस्तकं किमपि बालकथा सप्ततिः। बालकथा सप्ततिः
इत्यस्य अर्थः अस्ति बालकानां कृते कथाः बालककथाः और बालककथानां सप्ततिः बालककथा सप्ततिः। बालानां कृते अत्र सप्ततिः कथाः सन्ति। कति? सप्ततिः कथाः। हिंदी भाषया न अत्र वदामि, न आङ्ग्लभाषया, केवलं संस्कृतेन एव ध्यानेन शृणोतु। अहं शनैः शनैः एव वाचनं करोमि। शोभनं। प्रथमा कथा अस्ति सरलता। काशी हिंदू विश्वविद्यालयस्य निर्माणाय धनसंग्रहं कर्तुं कदाचित् मदन मोहन मालवीयः रंगून नगरं गतवान्। रंगून नगरं नाम इदानीं वर्मा नगरम्। यतः यतः अर्थात यतोहि, यतोहि इत्यस्य अर्थे यतः शब्दः अत्र प्रयुज्यते। यतः तस्मिन् नगरे वाणिज्येन धनं संगृहीतवन्तः भारतीयाः बहवः आसन्। शोभनम्। मालवीय वर्यः कस्यचित् कोट्यधीशस्य गृहम् अगच्छत्। कोट्यधीशस्य नाम कोटिरूप्यकस्य स्वामी, तस्य गृहम् अगच्छत्। यस्य पार्श्वे कोटिरूप्यकं धनम् आसीत् तस्य गृहं मदन मोहन मालवीयः अगच्छत्। तत् गृहं नितरां साधारणम् आसीत्। नितरां नाम अत्यधिकम्। कस्मिंश्चित् प्रकोष्ठे कटस्य उपरि कश्चन उपविष्टवान् आसीत्। सः मालवीयं स्वागतीकृत्य मंचे उपावेशयत्। उपावेशयत् स्वागतीकृत्य नाम स्वागतं कृत्वा। मालवीयः तम् अपृच्छत्। श्रेष्ठिवर्यः क्व, क्व नाम कुत्र, अर्थात यह कोटिरूप्यकस्य स्वामी वर्तते सः कुत्रो। स मया द्रष्टव्यः। मया काशीतः आगतम्। मदन मोहन मालवीयः इति मम नाम इति। तदा
सः सज्जनः अवदत् भवता द्रष्टुम् इष्टः जनः अहमेव। भवता प्रेषितं पत्रं प्राप्तम् अस्ति मया इति। काशीनगरे कश्चन महान् विश्वविद्यालयः प्रतिष्ठापनीयः इति मम इच्छा। तदर्थं यत् धनम् आवश्यकं तस्य संग्रहाय अहम् अत्र आगतः अस्मि इति अवदत् मालवीयः। श्रेष्ठी नाम धनिकः झटिति गणकम् आहूय, गणकं नाम स्वामिनः धनस्य गणनां यः करोति सः गणकः, तम् आहूय चेक् पत्रं लेखयित्वा तदुपरि हस्ताक्षरं कृत्वा तत् मालवीयाय अयच्छत्। तत्र लिखितम् आसीत् 5,00,000 रूप्यकाणि इति। चेक पत्रस्य उपरि किं लिखितवान्? लिखितम् अस्ति 5,00,000 रूप्यकाणि इति। विशेष प्रार्थनां विना एव महामूल्यकस्य चेक पत्रस्य प्राप्त्या नितरां संतुष्टः मालवीयः श्रेष्ठिने धनिकाय हृदयपूर्वकं कृतज्ञतां समर्प्य भवतः एतत् सरलं जीवनं मयि आश्चर्यं जनयति इति अवदत्। तदा श्रेष्ठी अवदत् बाल्ये कश्चन पंडितः माम् अध्यापितवान्। स सदा बोधयति स्म। धनिकत्वं प्राप्येत चेदपि जीवने सरलता न परित्यक्तव्या इति। तत् वचनम् अहं सदा पालयामि। आडंबराय धनव्ययं न करोमि। विश्वविद्यालयस्य निर्माणाय यथाशक्ति मया धनं दत्तम्। अग्रे आवश्यकता यदि आपतेत् तर्हि भवता अहं सूचनीयः निस्संकोचम्। अहं यथाशक्ति
साहाय्यं करिष्यामि इति। भवान् अस्ति प्रातः स्मरणीयः महात्मा इति उक्त्वा तं मालवीयं प्रणम्य ततः निर्गतवान्। भवान् अस्ति प्रातः स्मरणीयः महात्मा इति उक्त्वा तं प्रणम्य, तं धनिकं प्रणम्य ततः निर्गतवान् मालवीयः। शोभनं मया शनैः शनैः मंदेन पठितम्। शोभनम्। इदानीं टिप्पणी माध्यमेन, कमेंट इति माध्यमेन अत्र टिप्पणीं कृत्वा सूचयतु कियत् प्रतिशतम् अवगतं भवता भवत्या वा। शोभनम्। टिप्पणीम् अवश्यमेव कुर्यात्। तो अद्य एका कथा मया पठिता, इतो अग्रे द्वितीया कथा। तस्याः कथायाः नाम वर्तते गुरोः वचनस्य पालनम्। शोभन। चलो आगामिन्यां कक्षायां मेलनं करिष्यामः। प्लेलिस्ट मध्ये एक कॉलम इति भविष्यति, संस्कृतावबोधनाभ्यासः इति नाम्ना। तत्र क्लिक इति कृत्वा सर्वाः कथाः श्रोतुं शक्नुवन्ति सर्वे। शुल्कः नास्ति अत्र। एषा ऑनलाइन पाठशाला निःशुल्कत्वेन चलति। अस्माकं मुख्यं ध्येयं लक्ष्यं च वर्तते संस्कृत भाषायाः व्यापकत्वेन सर्वत्र प्रचारः प्रसारः भवेत्। शोभनम्। चलन्तु। सर्वेभ्यो नमः।